हर हर नमः பார்வதி ஹர ஹர மகாதேவா. தென்னாருடைய சிவனே போற்றி. ஆகமார்த்தந்த தேவானாம் கமனார்த்தந்த ரக்ஷதாம் ध्रुवं राजा वरुणो ध्रुवं देवो बृहस्पतिः पर्वत इवाविचाजलिः राष्ट्रमुदारजा अतरे सन्तु शत्रवः शुभमुहूर्तोऽस्तु कृष्णास्महव्ये नमसोपसत्य राजान् अभिजा वर्तयन्तः पवित्रं कृत्वा सगुरुं प्रार्थ्य विदये सर्वविद्यानां दक्षिणामूर्तये नमः। अस्मदाचार्यपर्यन्ता वन्दे गुरुपरम्परा। सजिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ममोपाक्त समस्त दुरितक्षयद्वारा श्रीपरमेश्वरप्री तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव गौरीपदे अङ्घ्रियं अविघ्नेन परिसमाप्त्यर्थम् आदौ विघ्नेश्वरपूजां करिष्ये। यस्य कृत्या पात्रे गन्ध पुष्प चदैः क्षुभ्य गणपति बिंबं संस्थाप्य ॐ ह्रीं आधारशक्तये नमः। महानन्दाय नमः। धर्माय नमः। ज्ञानाय नमः। वैराग्याय नमः। ऐश्वर्याय नमः। पद्माय नमः। परमेश्वरे गणपत्यासनाय नमः। गणपति मूर्तये नमः। शिवदनयवरिष्ठं सर्वकल्याणमूर्तिं परगुणकमलहस्तं भूषितं मोदकेन अरुणकुसुममाला व्याललम्बोदरन्तं मम हृदयनिवासं श्रीगणेशं नमामि। ॐ ग्लौं गणपते विद्यादेहाय नमः। ॐ ग्लौं नेत्रेभ्यो नमः। गणपति हुं भवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनम्। महागणपतिं ध्यायामि। महागणपतिम् आवाहयामि। आवाहन स्थापन निदान सन्निरोधन नवकुण्डन कालत्रयेद्धेनो समुद्रामृतस्य महागणपतये नमः। पाद्यं समर्पयामि। महागणपतये नमः। आचमनीयं समर्पयामि। महागणपतये नमः। अर्घं समर्पयामि। महागणपतये नमः। समर्पयामि। महागणपतये नमः। आनन्दनमाचमनीयं समर्पयामि। महागणपतये नमः। समर्पयामि। महागणपतये नमः। वेदार्थमक्षदान् समर्पयामि। महागणपतये नमः। आभरणार्थमक्षदान् समर्पयामि। महागणपतये नमः। परिमलगन्धान् धारयामि। नित्यपुष्टाङ्करेषणे ईश्वरेकं सर्वभूतानां दामिहो भक्वये श्रिया। महागणपतये नमः। कलशोपरि हरिता कुङ्कुमं समर्पयामि। महागणपतये नमः। पुष्पमालां समर्पयामि। महागणपतये नमः। पुष्पैः सम्बोधयामि। महामुखाय नमः। ॐ एकदन्ताय नमः। ॐ कपिलाय नमः। ॐ गजकर्णकाय नमः। गन्धमन्दपुष्पाणि समर्पयामि। महागणपतये नमः। धूपमाग्रापयामि। ेभ्यस्तदालवेदो भग्नन्यजन्मना दर्शयामि। भोर्भवस्वः गणपतये स्वाहा। ताम्बूलादिकं निवेदयामि। वेदान्तरमात्मनीजं समर्पयामि। ॐ आदिपूज्याय देवाय गन्धमोदकशालिने वल्लभा प्राणकान्ताय श्रीगणेशाय मङ्गलम्। महागणपते नमः। कर्पूरनीराजन ज्योतिः मूलमन्त्रं यथा सिद्धिर्जपित्वा गायत्रीं जपित्वा ॐ मुदाकरातमोदकं मोदकं तदा विमुक्तिसाधकं कलाधरावदंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिदेवदैत्यकं नदासुभासुनाथकं नमामि तं विनायकम्। न तेतरादिभीकरं नवोदितार्कभास्वरं नमः सुरारिनिर्झरं नदादिकापदुर्धरम् सुरेश्वरं निजेश्वरं गजेश्वरं गणेश्वरं महेश्वरं नमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेधरोधरं वरं वरे भवत्तमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृता नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोऽखिभाजनं पुरारिपूर्वनन्दनं सुरारिकल्मसर्वणम् प्रभञ्जनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। निरान्तकान्तदन्तकान्तमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तरम् निरन्तरे निरन्तरं वसन्तमेव योगिनां तमेव सन्धिचिन्तयामि सन्ततम्। महागणेश पञ्चरत्नमादरेण योऽन्वहं प्रजल्पदीपपादले स्मरन् गणेश्वर। आरोहदामसोषदां सुसागिनीं सुपुत्रदां समायुधायुरष्टभूतिमभ्युमैति शोचिरात्। गोप्रातं गृहाणातत्कृतं सिद्धिर्भवति एव सुप्रदागणाधिपा। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा। गुरुवे देवा सर्वकार्येषु सर्वदा सर्वदेवा श्रेष्ठ विघ्नेश गणनायका। कर्म तत्कर्म सबलं गुरु। महागणावलिमान्तरिं समर्पयामि। अक्षतान् गृहीत्वा शुक्लां वरदरं विघ्नं शशिवर्णं चतुर्भुजं प्रसन्नवदनं जायेत् सर्वविघ्नोपशान्तये। ॐ भूः प्राणानादम्या ममोपाक्त समस्त दुरितक्षेद्वारा श्रीपरमेश्वरप्रीत्यर्थं मानसं वाचिकं पापं कर्मणा समुपार्जितं श्रीशिवस्मरणेनैव जपोहजनसंशयाः स्थितिः सम्बोधदावारः नक्षत्रं शम्भुरेव च योगस्य करणं चैव सर्वं सम्भुभजं जगत्। शिवशिवादिशिवस्यादिपरमेश्वरस्याचिञ्चया परिपजया शक्त्या प्रियमाणस्य शिवशम्भोराज्ञया प्रवर्तमानस्याद्यब्रह्मणाः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूर्द्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे सहाब्दे अस्मिन् वर्तमाने विपकारिके प्रभवाति षष्टिसंवत्सराणामिति इतानि शुभकृतनाम संवत्सरे उत्तरायणे वसन्तऋतौ मेषमासे शुक्लपक्षे अस्यां चतुर्थ्यां सुपतितो वासराः सौम्यवासर संयुक्तायां ज्येष्ठा नक्षत्र संयुक्तायां शुभनक्षत्र शुभयोग शुभकरण एवं गुण सकल विशेषण विशिष्टायाम् अस्यां चतुर्थ्यां सुपतितो ममोपाक्त समस्त दुरितक्षयद्वारा श्रीपरमेश्वर प्रीत्यर्थम् अस्य देवदेवस्य महादेवस्य अखिलाण्डकोटि ब्रह्माण्डनायकस्य सकलजगतां सृष्टिस्थिति संहार तिरोभाव अनुग्रह पञ्चकृत्य कारणः भगवतः परमेश्वरस्य मूषिकवागनस्य मोदकप्रियस्य कवितन्नालीकेरलड्डुकप्रियस्य। महागणपतेः प्रसादेन अनुग्रहेण च कुक्कुटकृतस्य सुन्दरमगस्य मयूरवागनस्य श्रीवल्लीदेवनेनाम्बिका समेत शिवसुब्रह्मण्यस्वामिनः प्रसादेन अनुग्रहेण च देवदेवात्मा देवता सार्वभौमाखिलाण्डकोटिब्रह्माण्डनायकस्य ईशानतत्पुरुषघोरवामदेव सत्योजात पञ्चमुखस्वरूपस्य श्री शृङ्गारवल्यम्बिका समेत शिवपुरनाथ परमेश्वर प्रसादेन अनुग्रहेण च श्री अभयप्रदाम्बिका समेत गौरी मायूरनाथ परमेश्वर प्रसादेन अनुग्रहेण च पाठशालायां विशेषकरुणामूर्तेः मनोन्मणि अम्बिका समेत महासदाशिवमूर्तेः प्रसादेन अनुग्रहेण च इच्छाज्ञानत्रिगुणात्मिकस्वरूपिण्यायाः सचामरभावानि शव्यदक्षिणसेवितायाः दुर्गालक्ष्मी सरस्वती त्रिगुणात्मकस्वरूपिणी इच्छाज्ञानत्रिगुणात्मकस्वरूपिण्यायाः श्री मेरुवासिन्यायाः अनुग्रहप्रसादेन अनुग्रहेण च राजराजेश्वर्यम्बिकायाः अष्टादशभुजमहालक्ष्मीदुर्गाम्बिकायाः प्रसादेन अनुग्रहेण च यजमानस्य गोत्रोद्भवस्य कौण्डिन्यगोत्रोद्भवस्य श्रवणनक्षत्रे महररासुदास वीरङ्गटसत्यनारायणमूर्तिनामधेयस्य पुनर्वसुनक्षत्रे मिथुनरासु जातायाः श्रेषाश्रीनाम्न्याः चित्रानक्षत्रे तुलारासु जातायाः आनन्दलक्ष्मी सौभाग्यानाम्न्याः अश्विनीनक्षत्रे मेषराजस्य प्रणव आदित्यानामधेयस्य सककुटुम्बानां कौशिकगोत्रोद्भवस्य रुद्रानक्षत्रे मिथुनरासु जातस्य वेङ्कटाचलं नामधेयस्य महानक्षत्रे सिंहरासु जातायाः पार्वतीनाम्न्याः उत्तरपल्गुनीनक्षत्रे कन्यारासु जातस्य दिलीप राधाकृष्णनामधेयस्य रोहिणीनक्षत्रे जातायाः दीपमरगतं नाम्न्याः विशाहानक्षत्रे वृश्चिकरासु जातायाः अनेका पार्वतीनाम्न्याः उत्तरप्रोटपदानक्षत्रे मीनरासुदस्य लक्ष्मीनटराजन्नाम्न्याः सककुटुम्बानां जन्मनक्षत्रे जन्मरासुदस्य अविनाशनामधेयस्य लोकक्षेमार्थं नैत्रव काश्यपगोत्रोद्भवस्य पूर्वफल्गुनीनक्षत्रे सिंहराजस्य भवानी नाम्न्याः सककुटुम्बानां कोट्टनुल्लगोत्रोद्भवस्य जन्मनक्षत्रे अश्विनीनक्षत्रे मेषराजस्य चक्रपाणिनामधेयस्य मूलानक्षत्रे धनुराजस्य भारतीनाम्न्याः उत्तराषाढनक्षत्रे महरराजस्य सायप्रकाशितानाम्न्याः सककुटुम्बानां श्रीवत्सगोत्रोद्भवस्य पूर्वप्रोट्टपदानक्षत्रे मीनरासु जातायाः वत्सलानाम्न्याः उत्तराषाढनक्षत्रे धनुराजस्य प्रकाशनामधेयस्य चित्रानक्षत्रे तुलारासु जातस्य प्रसन्नानामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकरासु जातायाः सीतालक्ष्मीनाम्न्याः पूर्वफल्गुनीनक्षत्रे सिंहराजस्य सुब्रह्मण्य सञ्चित्रामधेयस्य रेवतीनक्षत्रे मीनरासु जातस्य रामकृष्णनामधेयस्य सदविनक्षत्रे कुम्भराजस्य रामन्नामधेयस्य स्वातिनक्षत्रे तुलारासु जातायाः शुभलक्ष्मीनाम्न्याः महानक्षत्रे सिंहराजस्य गणेशबाबुनामधेयस्य कुटुम्बानां चर्लगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य रमेश नामधेयस्य मन्दपुरिगोत्रोद्भवस्य पुष्यनक्षत्रे खट्करराजस्य अनीश राघव याट्टपल्ली नामधेय सककुटुम्बानां मन्दपुरिगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य शरण् याट्टपल्ली नामधेय सककुटुम्बानां सौकानुलगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य ऋषिराघव नामधेय सककुटुम्बानां सौकानुलगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य अन्विता नाम्न्याः सककुटुम्बानां श्रीवत्सगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य पाणिराजशेखर मुकला नामधेय सककुटुम्बानां सुरगनुल्ला गोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य श्रीधर्तल्ला नामधेयस्य उलिट्लगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य वेङ्कटయ్య नायुडु नामधेय सककुटुम्बानां सौकनल्लगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य ऋत्विक् राघव नामधेय सककुटुम्बानां कोट्रपल्लगोत्रोद्भवस्य श्रेष्ठानक्षत्रे खट्कराजस्य चक्रपाणि कोकिनो नामधेय सककुटुम्बानां प्रणव वरिनुल्लगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य प्रणव बन्दलानाम् आश्लेषानक्षत्रे खट्कराजस्य प्रणव बन्दलानामधेय सककुटुम्बानां मामिलगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य रमेश नागदुम्ला नामधेय सककुटुम्बानां विक्रममहर्षिगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य कृष्णा कुन्दमल्ला नामधेय सककुटुम्बानां पट्टगणपगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य धनुष्पाशिरेड्डी नामधेय सककुटुम्बानां बातुलाशगोत्रोद्भवस्य आश्लेषानक्षत्रे जातायाः तन्विलक्ष्मीकान्ती नाम्न्याः सककुटुम्बानां दूर्वासगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य अङ्गित् नामधेय सककुटुम्बानां पट्टगणपगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य तन्वी पासिरेड्डी नामधेयस्य सककुटुम्बानां धान्यालगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य अद्वैत आनन्दनामधेय सककुटुम्बानां मुनिनल्लगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य यासुत् रेड्डी नामधेय सककुटुम्बानां ताडिपल्लिगोत्रोद्भवस्य पूर्वाषाढानक्षत्रे धनुराजस्य पूजिता कुम्ला नामधेय सककुटुम्बानां ताडिपल्लिगोत्रोद्भवस्य रेवतीनक्षत्रे मीनरासुदो जातस्य चाणक्य कुम्ला नामधेयस्य सककुटुम्बानां काश्यपगोत्रोद्भवस्य रोगिणीनक्षत्रे विष्णु अपलराज नामधेय सककुटुम्बानां कपिलगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य शिशिरा लक्ष्मीनाम्न्याः सककुटुम्बानां। नेमिपल्ल गोत्रोद्भवस्य जन्मनक्षरे जन्मराजस्य हर्षवर्धन मरपारेड्डी नामधेय सककुटुम्बानां साण्डिल्यस्य गोत्रोद्भवस्य जन्मनक्षरे जन्मराजस्य ऋषिका सायिनाम्न्याः सककुटुम्बानां नकुलगोत्रोद्भवस्य जन्मनक्षरे जन्मराजस्य राजशेखराज सम्बङ्गी नामधेय सककुटुम्बानां चण्डकुलगोत्रोद्भवस्य जन्मनक्षरे जन्मराजस्य पाशुनागपन् नामधेय सककुटुम्बानां कचनुल्लगोत्रोद्भवस्य जन्मनक्षरे जन्मराजस्य प्रजेश नामधेय सककुटुम्बानां बनुबालगोत्रोद्भवस्य जन्मनक्षरे जन्मरासु जातायाः श्रीमयी नाम्न्याः सककुटुम्बानां ऊर्तल्लगोत्रोद्भवस्य कृत्तिकानक्षरे नवरासु जातस्य श्रीनिवासरापुरी नामधेय सककुटुम्बानां काश्यपगोत्रोद्भवस्य जन्मनक्षरे जन्मराजस्य विराज विरासान्त नामधेय सककुटुम्बानां काशीगोत्रोद्भवस्य जन्मनक्षरे जन्मरासु जातायाः विराजिता विनय नामधेय सककुटुम्बानां पशुपतिगोत्रोद्भवस्य जन्मनक्षरे जन्मराजस्य प्रभाकर कोण्डरु नामधेय सककुटुम्बानां पैडिपालगोत्रोद्भवस्य जन्मनक्षरे जन्मरासु जातायाः धार्मिकानाम्न्याः सककुटुम्बानां धान्यपालगोत्रोद्भवस्य जन्मनक्षरे पूर्वाषाढानके धनुराजस्य भानुचन्द्रपेण्टकोडा नामधेय सककुटुम्बानां काश्यपगोत्रोद्भवस्य जन्मनक्षरे जन्मराजस्य वेणुगोपाल मुनिकुण्डा नामधेय सककुटुम्बानां नकुलगोत्रोद्भवस्य हस्तानक्षरे कन्याराजस्य धनुषम्पति नामधेय सककुटुम्बानां शिरुमामिलगोत्रोद्भवस्य मूलानकृत धनुराजस्य श्रीनिवासभजन्ला नामधेय सककुटुम्बानां श्रीमामिलगोत्रोद्भवस्य जन्मकृत्तिकानक्षरे जातस्य जातायाः अलैक्या भजन्ला नामधेय सककुटुम्बानां काशीपालगोत्रोद्भवस्य जन्मनक्षरे जन्मराजस्य नवीन सिलुकुरी नामधेय सककुटुम्बानां सौकिना ब्रह्मटिमगोत्रोद्भवस्य जन्मनक्षरे जन्मराजस्य विनान् कासुला नामधेय सककुटुम्बानां सरुगुनल्लगोत्रोद्भवस्य जन्मनक्षरे पूर्वल्गुनी नक्षरे जन्मराजस्य साई सन्दीप् रेड्डी अणिका नामधेय सककुटुम्बानां मल्लित्रं गोत्रोद्भवस्य जन्मनक्षरे जन्मराजस्य शेषुबाबु नामधेय सककुटुम्बानां मताल्यगोत्रोद्भवस्य मूलानक्षरे धनुराजस्य धारणी नामधेय सककुटुम्बानां हरितगोत्रोद्भवस्य पुरप्रोट्वरानक्षरे कुम्भराजस्य स्वामिनाथ शर्मन्नामधेयस्य मृगशीर्षो नक्षत्रे मिथुनराशु जातायाः सत्यानाम्न्याः उत्तरबल्गुनी नक्षत्रे कन्याराजस्य कृष्णशर्मन्नामधेयस्य उत्तरबल्गुनी नक्षत्रे कन्यारासु जातस्य रामशर्मन्नामधेय सककुटुम्बानां विपर्लगोत्रोद्भवस्य पुष्यनगरे कटकराजस्य श्रीनिवासप्रसाद दास्ती नामधेय सककुटुम्बानां मृगशीर्षो नक्षत्रे मिथुनराशु जातस्य सत्यनाग मनोज्कुमार नामधेय सककुटुम्बानां आर्द्रानक्षत्रे मिथुनराशु जातायाः साई लक्ष्मीनाम्न्याः रेवती नक्षत्रे मिथुनराशु जातायाः ललिता बिन्दानाम्न्याः पूरभाद्रानक्षत्रे कुम्भराजस्य रामकृष्ण शिवाजी नामधेय सककुटुम्बानां भारद्वाजगोत्रोद्भवस्य अश्विनी नक्षत्रे मेषराजस्य कल्याणरामन्नामधेयस्य श्रवणनक्षत्रे महाराजदास गिरिजा रामन्नामधेयस्य कृत्तिका नक्षत्रे रभराजदास त्र्यम्बक कार्तिक नामधेयस्य शतभिनक्षत्रे कुम्भराजदास नन्दिनी कार्तिक नामधेय सककुटुम्बानां कौण्डल्यस्य गोत्रोद्भवस्य पूर्वबलनगरे सिंहराजस्य वेङ्कटरामन्नामधेयस्य अश्विनी नक्षत्रे मीनरासु जातायाः प्रियवर्धिनी वेङ्कटरामन् नामधेयस्य पूराषाढनरराजस्य आकाश नामधेय सककुटुम्बानां पूर्वभद्राजस्य विकेश नम्बियार् नामधेयस्य कृत्यानगरे बरासुदास्य नदिया विकेश नाम्न्याः कृत्यानगरे बरासु जातायाः तमन्ना विकेश नामधेयस्य महानगरे सिंहरासु जातायाः जातस्य गोपालकृष्णनामधेयस्य चित्रानगरे तुलारासु जातायाः उषा नाम्न्याः सककुटुम्बानां भारद्वाजगोत्रोद्भवस्य पूर्वबलिनगरे सिंहराजस्य डाक्टर् के सुरेश नामधेयस्य शतभिनक्षरे कुम्भराजस्य प्रिया नाम्न्याः मृगशीर्षो नक्षत्रे मिथुनरासु जातायाः दिव्यानाम्न्याः रोगिणी नक्षत्रे श्रीनिवास नामधेयस्य आत्रेय गोत्रोद्भवस्य ज्येष्ठानगरे वृश्चिकरासु जातस्य कन्नन् नामधेय सककुटुम्बानां पशुपनेति गोत्रोद्भवस्य पूर्वभद्रानक्षत्रे मदन् नामधेयस्य उत्तरभद्रानक्षत्रे भवानी नाम्न्याः महानगरे सिंहराजस्य लहरी नाम्न्याः पुष्यनगरे कर्कराजस्य विश्रुत नामधेयस्य पुष्यनगरे कर्करासु जातस्य वितेश नामधेयस्य सककुटुम्बानां जन्मनक्षत्रे सिंहराजस्य आवलरङ्गय्या नामधेयस्य जन्मनक्षत्रे जन्मरासु जातायाः आवल सत्यवती देवी नाम्न्याः सककुटुम्बानां वसन्तकुलगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य नागलक्ष्मीता नामधेयस्य सककुटुम्बानां जन्मनक्षत्रे जन्मराजस्य सुधिराता नामधेयस्य जन्मनक्षत्रे जन्मरासु जातायाः सुमाता नाम्न्याः जन्मनक्षत्रे जन्मरासु जातस्य ध्रुववाता नामधेयस्य जन्मनक्षत्रे जन्मरासु जातस्य प्रणवाता नामधेयस्य सककुटुम्बानाम् अनुपालगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराजस्य वेङ्कटरामण शुक्ला नामधेयस्य जन्मनक्षत्रे जन्मरासु जातायाः नलिनी शुक्ला नाम्न्याः जन्मनक्षत्रे जन्मरासु जातायाः भव्या श्रीशुक्ला नाम्न्याः जन्मनक्षत्रे जन्मराजस्य साई शुक्ला नाम्न्याः सककुटुम्बानां पशुपुनेति गोत्रोद्भवस्य पुनर्वसुनक्षत्रे राजस्य पण्डित कनकेश्वर नामधेयस्य अश्विनी नक्षत्रे मेषराजस्य भानुप्रिया नाम्न्याः सककुटुम्बानां गोत्रकुलगोत्रोद्भवस्य अश्विनी नक्षत्रे मेषराजस्य प्रदीप नामधेयस्य उत्तरबल्गुनी नक्षत्रे कन्याराजस्य सरोजा नाम्न्याः श्रवणनक्षत्रे महाराजस्य अजय ऋत्विक् नामधेयस्य पुष्यनक्षत्रे कर्कराजस्य अनिश कार्तिक नामधेयस्य जन्मनक्षत्रे जन्मराजस्य उमा महेश्वरी नाम्न्याः सककुटुम्बानां मातुलासगोत्रोद्भवस्य रेवतीनक्षत्रे मिनरासुदास्य वंशी कृष्णप्रसाद नामधेयस्य आर्द्रानक्षत्रे मिनरासु जातायाः श्वेता नाम्न्याः। पूर्वबल्कनीनगरे सिंहराजस्य ध्रुवौ साय नामधेयस्य मूलानगरे धनुराजस्य त्यागश्री अनिका नाम्न्याः मकररासु जातस्य दिगम्बर राव नामधेयस्य मकररासु जातायाः सत्यवती नाम्न्याः सककुटुम्बानां नित्युण्डिलगोत्रोद्भवस्य पूर्वबल्कनीनगरे सिंहराजस्य श्रीनाथ नामधेयस्य पुनर्वसु नक्षत्रे धनरासु जातायाः सार्वरी नाम्न्याः पूर्वाषाढ मान्या नामधेयस्य सककुटुम्बानां कौण्डिन्यस्य गोत्रोद्भवस्य रेवतिनगरे मीनराजस्य सुनील कुमार बन्तपल्ली नामधेयस्य बबरिनक्षत्रे मेधराज श्रीलेखा नाम्न्याः श्रवणनगरे महाराज सञ्जना नाम्न्याः रोगनगरे अपराधस्य साम्राट् नामधेयस्य सिंहरासु जाताजाः लक्ष्मीपति नाम्न्याः वृश्चिकरासु जाताजाः विमला नाम्न्याः सककुटुम्बानां भारद्वाज गोत्रोद्भवस्य आर्द्रानगरे धनराज जानकी नाम्न्याः पूर्वप्रोटपदाय कुम्भराजस्य कामाक्षी नामधेयस्य उत्तरप्रोटपदानगरे मीनरासु जातस्य सन्तानगोपालकृष्ण नामधेयस्य नैत्रिकाश्यपगोत्रोद्भवस्य विशाहनगरे तुलरासु जातस्य शङ्करसर्वन्नामधेयस्य आर्द्रानगरे जाताजायाः नीलायदाक्षी नाम्न्याः श्रवणनक्षत्रे महाराजस्य दीपा नाम्न्याः उत्तरबल्गुणनगरे स्मराजस्य विश्रुत नामधेयस्य विश्वनाथ नामधेयस्य विशाहनक्षत्रे वृश्चिकरासुदास्य कृष्णा नामधेयस्य सककुटुम्बानां स्वाधीनगरे तुलारासु जातस्य मङ्गलमनस्विनी नामधेय सककुटुम्बानां भारद्वाज गोत्रोद्भवस्य उत्तरप्रोटपदानगरे नटराजशर्मन्नामधेय सककुटुम्बानां नन्दीश्वरगोत्रोद्भवस्य जन्मनगरे जन्मरासु जातायाः आगवरपु परिमलादेवी नाम्न्याः उत्तरबल्गुणनगरे सिंहराजस्य श्रीनिवासराव नामधेयस्य श्रवणनगरे महाराजासुदास्य पबिता ज्योति नाम्न्याः रोगिणीगणपराजस्य साई स्वाधीनक्षत्रे तुलरासु जातायाः प्रबल्क्या नाम्न्याः जन्मनक्षत्रे धनुराजस्य जोशी नामधेयस्य सककुटुम्बानां हरितगोत्रोद्भवस्य मूलानगरे धनुराजस्य राजारामन्नामधेयस्य कृत्तिकानगरे जातायाः मीनाक्षी सुन्दरी नाम्न्याः पूर्वप्रोटपदानगरे मीनराजदास्य शङ्कर सुब्रह्मण्यनामधेयस्य रेवतीनगरे मीनराजदास्य नागराजनामधेयस्य पूर्वभूमिनगरे सिंहराज जातायाः मीनाक्षी सुब्रह्मण्यनाम्न्याः कौशिकगोत्रोद्भवस्य पूर्वाषाढ बालां बालनामधेय सककुटुम्बानां भारद्वाज गोत्रोद्भवस्य हस्तानगरे कन्याराजदास्य शिवशङ्करनामधेयस्य हस्तानगरे कन्यारासु जातायाः भुवनेश्वरीनाम्न्याः रोगिणी हृदयराजदास्य श्रीशानाम्न्याः उत्तराषाढानके महाराजदास्य अनया नाम्न्याः अनुराधनके वृश्चिकराजदास्य राजशेखरनामधेयस्य सककुटुम्बानां पराशरगोत्रोद्भवस्य जन्मनगरे जन्मराजस्य सिलुकुरीनामधेयस्य जन्मनगरे जन्मराजस्य वेङ्कटसत्यसुब्रह्मण्यनामधेयस्य जन्मनगरे जन्मरासु जातायाः श्यामलादेवी नाम्न्याः जन्मनगरे जन्मरासु जातायाः लक्ष्मी ऐश्वर्या नाम्न्याः जन्मनगरे जन्मरासु जातायाः गायत्री अनन्या नाम्न्याः जन्मनगरे जन्मरासु जातस्य श्रीपाद सोमेश्वर आदित्या नामधेयस्य सककुटुम्बानां जन्मनगरे पूर्वप्रोटः कुम्भराजदास्य तिलकं नामधेयस्य सककुटुम्बानाम् आश्लेषानक्षत्रे कटकराजदास्य श्रीरामचन्द्रमूर्तिनामधेयस्य ज्येष्ठानगरे वृश्चिकरासु जातायाः इन्द्राणी नाम्न्याः पूर्वबल्गुणनगरे सिंहराजदास्य सरयूसाय नामधेयस्य सककुटुम्बानां क्षेमारोग्यदा सिद्ध्यर्थं धनगणक वस्तुवागन लक्ष्मीकटाक्ष भुवनभवन भोग्यदा सिद्ध्यर्थं कुटुम्बे नित्यकल्याण नित्यश्रीः सौशील सौलभ्य सौहार्द सौमनस्यात् सकलसम्पत् अवाप्त्यर्थं जातकवशात् गोचाररीत्या च जन्मनक्षत्रे जन्मराशिवशात् नामनक्षत्रे नामराशिवशात् द्रेक्कालवशात् होरावशात् कालतः उपद्रववशात् नवांश द्वादशांश त्रिंशांशवशात् ये ये ग्रहाः शुभस्थाने स्वस्थिताः स्तैः स्तैः क्रियमाण करिष्यमान सूचितभावितागामि दुष्टारिष्टपरिहारद्वारा सततं शुभ एकादशस्थानबलावाप्त्यर्थम् आदित्य सोम अङ्गारकबुध बृहस्पति शुक्रशनीश्चर राहुकेतूनाम् आदित्यादि नवानां ग्रहाणाम् आनुकूल्यता सिद्ध्यर्थं चतुर्हृदय मन्त्र यन्त्र तन्त्राभिचार विश्वशूरणवस्याकर्षणस्तम्भनमोकन उच्चाटन विद्वेषणादि प्रयोगादिभ्यः रक्षाप्राप्त्यर्थं धनलक्ष्मी धान्यलक्ष्मी सन्तानलक्ष्मी सौभाग्यलक्ष्मी वीर्यलक्ष्मी विजयलक्ष्मी सत्यलक्ष्मी सर्वसाम्राज्य अष्टलक्ष्मी परिपूर्ण कृपाकटाक्षदा सिद्ध्यर्थं मानवमानविकानां सकलविद्यापारङ्गदा सिद्ध्यर्थं कन्यकानां ब्रह्मचारीणां वरदक्षिणविकीर्ण अतिशीघ्रमेव कल्याणप्राप्त्यर्थं दम्पतीनाम् अन्योन्यप्रेमाविद्यर्थं शासिनीनां दीर्घ सौमङ्गलता प्राप्ति नदीपूपजरागादेशो जलसम्पूर्णता प्राप्त्यर्थम् उद्योगस्थलानाम् उद्योग प्रतिबन्धकनिवारणः कोटिकोटि लाभकरसिद्ध्यर्थं श्री महासदाशिवमूर्तेः अनुग्रहसिद्ध्यर्थम् अस्यायां पाठशालायाम् अनुष्ठीयमान प्रातःकाल विशेष रुद्रचमकपारायण हवनादिकं च अगम् अद्य करिष्ये। तदङ्गं सर्वोपकरणशुद्ध्यर्थं शुद्ध्यर्थशुद्धि पुण्याकवाचनं च अद्य करिष्ये। ॐ यो वेदां ब्रह्मणो वेदाम् अमृतेन आयत्कीर्तिं प्रजां तदुः। गणानां त्वा गणपतिं हवामहे कविं कवीनां ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोदभिः। ॐ ग्लां ग्लौं गं गणपतये नमः। यदास्थानं प्रतिष्ठापयामि ॐ श्री गुरुभ्यो नमः। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनम्। ॐ महागणपतये नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां हृदये भवरोगिणां सर्वविद्यानां दक्षिणामूर्तये नमः। सदाशिवसमारम्भां श्रीगन्धाचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परा। सद्गुरुचरणारविन्दाभ्यां नमः। अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोरऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्ति स्वरूपो यो सावादित्य परमपुरुषस्य एष रुद्रो देवता। अग्निकृतवायां षट्कायां तदरुद्रीयतपे विनियोगः। नमः शिवायेति बीजं शिवधरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्बसदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः। अग्निहोत्रात्मने अमृताभ्यां नमः। दर्शपूर्णमासात्मने दर्शनीभ्यां नमः। चातुर्मास्यात्मने मध्यमाभ्यां नमः। निरोधवसुमन्तात्मने अनामिकाभ्यां नमः। ज्योतिषोमात्मने कनिष्ठिकाभ्यां नमः। सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः। अग्निहोत्रात्मने दयाय नमः। दर्शपूर्णमासात्मने शिरसे स्वाहा। चातुर्मास्यात्मने शिखायै वसते। निरोधवसुमन्तात्मने कवचाय हुं। ज्योतिषोमात्मने नेत्रत्रयाय भूषणे। सर्वकृत्वात्मने अस्त्राय वरे। आपादानपस्तलान्तभुवनब्रह्माण्डमावेश्वरते ज्योतिष्पाणिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः हस्तो कामृतमेकमेकमणितं रुद्राण्डवाकाचपन्ने ध्यायेदीप्सितसिद्धये द्रवपदं विप्रो विचिन्तेत् शिव। ब्रह्माण्डव्याप्तदेहामरुतामासमानाव्यङ्गैः कण्ठे काला कनका कविशशिकला कण्ठकोदण्डहस्ता रेखारुद्राक्षमाला प्रकटविभवा साम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवा न प्रयच्छन्तु सौख्यम्। सञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे कामश्च मे गौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वाक्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे दत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे गोश्च मे व्रजोश्च मे क्षीरञ्च मे मृजञ्च मे यज्ञञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सुदिनञ्च मे। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते रुद्राय। नमस्ते रुद्रमन्यवभूतो दैरवे नमः। नमस्ते अस्तु तन्मने बाहुभ्यां ददे नमः। या शिवं बभूवते तनोः शिवाजरव्याया तपतया नो रुद्रं रय। या ते रुद्रस्य। तनोरघोरा पापगासिनी तया नस्तनुवासन्तमया गिरिसन्धा विजागसीः यामिषुं गिरिसन्धहस्ते विमर्शस्तवे शिवाङ्गिरिप्रदां गुरुमागिपुञ्जीः पुरुषं जगते शिवे नमसा गिरिसाक्षावदामसि यथा नः सर्वमिच्छगतयक्ष्मगुं सुमनादते अध्यवोचदधिभक्ता प्रथमोदेयो विषये अनेकश्च सर्वान् जम्भयन् सर्वाश्रयातु धान्यः असौ यस्ताम्रो अरुणपदपभ्रस्सु मङ्गलः ये चेमातुं रुद्रामितो दिक्सृता सहस्रतो वैशागुङ्गेण ईमहे अदव्यो वसत्पति नीलग्रीवो विलोकितः उदयनं गोपार्यः उदयनं विश्वाभूतानि चतुष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुरे अतो ये अस्य सत्त्वानो हन्तेभ्यो नमः प्रमुञ्चसन्मनस्तुभयोराग्नियोज्यात् याचते अस्तैरवपरादा भगवो मप अवदत्यरनस्त्वगुं सहस्राक्षदते कृते निषेकलया नामुका शिवो नः सुमना भव अनेदन्नस्येदव आपुरस्य निगन्वतिः याते हेतुर्नेणुत्तमते मभूवधेदनोः त्रयास्मान् विश्वदस्त्वमयक्ष्मया परिष्कृत नमस्ते अस्वायुधाय नारदाय विष्णवे उभाभ्यां तते नमो बाहुभ्यां तव तन्मने परिधे तन्मनो हेतिरस्मान् विनक्तु विश्वतः अथो येषु निस्तवारे अस्मन्निधेहित नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। हिरण्यवाहवे सेनान्ये दिदाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बभ्लुजाय विव्याधिने नानां पतये नमो नमो हरिकेशायोपभीतिने पुट्टानां पतये नमो नमो भवस्य जगतां पतये नमो नमो रुद्राय दाविने क्षेत्राणां पतये नमो नमः सूदाय हन्त्याय वनानां पतये नमो नमो रोहिताय तपतये पतये नमो नमो मन्त्रिणे वायुजाय कक्षाणां पतये नमो नमो भुवन्दये वायुवस्त्राय ओषधीनां पतये नमो नमो उच्चैर्घोराय क्रन्दयते पत्नीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः। नमः सामानाय निव्याधिनः व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिनैः तस्कराणां पतये नमो नमो वञ्चरे परिवञ्चरे स्थायूनां पतये नमो नमो निषेरवे परिचरायारण्यानां पतये नमो नमः श्रीभाविभ्यो दिगागुं दद्भ्यो मुट्टदां पतये नमो नमो सुमद्भ्यो न तन्तरभ्य प्रकृतानां पतये नमो नमः उट्नीनिने गिरिजराय कुलुञ्जानां पतये नमो नमः इषुमद्भ्यो तन्वाविभ्यस्तवो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यस्तवो नमो नमः आयच्छद्भ्यो विदृद्भ्यस्तवो नमो नमोऽस्यद्भ्यो विद्यभ्यस्तवो नमो नमः आसीनेभ्यः शयानेभ्यस्तवो नमो नमस्तमद्भ्यो जाग्रद्भ्यस्तवो नमो नमः तिष्ठद्भ्यो दावद्भ्यस्तवो नमो नमः सभाभ्यः सभापतिभ्यस्तवो नमो नमो स्वेभ्यः सपतिभ्यस्तवो नमः। नमः व्याधिनेभ्यो विविद्यन्तेभ्यस्तवो नमो नमः उगणाभ्यस्त्रिगुं हरिभ्यस्तवो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यस्तवो नमो नमो भ्रातेभ्यो राजपतिभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमो महाभ्यः नमो नमो रक्षिभ्यो रथेभ्यस्तवो नमो नमो रथेभ्यो रथपतिभ्यस्तवो नमो नमः सेनाभ्यो। सेनानिभ्यस्तवो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यस्तवो नमो नमश्चक्षभ्यो रथकारेभ्यस्तवो नमो नमः कुलालेभ्यः कर्मारेभ्यस्तवो नमो नमः पुञ्जित्रेभ्यो निदानेभ्यस्तवो नमो नमः इषिकृभ्यो नगरेभ्यस्तवो नमो नमो मृगयेभ्यः स्वनिभ्यस्तवो नमो नमः स्वभ्यः स्वपरिभ्यस्तवो नमः। नमो भवाय च रुद्राय च नमः सर्वाय च मधुबलये च नमो श्रीगण्डाय च नमः कपर्दिने च वियुक्तकेजाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिवभट्टाय च नमो मेढट्टमाय च मदे च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च समृद्धने च नमो अग्र्याय च प्रथमाय च नमः आसवे च शीघ्र्याय च शीभ्याय च नमः ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो जगन्याय च बुद्ध्याय च नमः श्रोध्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आलुदेनाय च सुरताय च नमः सूराय च विन्दते च नमो वर्मिणे च वरुथिने च नमो बिल्मिने च कवचिने च नमः सुराय च सुरसेनाय च नमो दुन्दुभ्याय च हनिन्दाय च नमो दृष्टवे च प्रभृताय च नमो दूताय च प्रहिताय च नमो निजङ्गिने च ज्योतिमते च नमः तीक्ष्णे च वेतार्जुने च नमः स्वायुधाय च सुरन्मने च नमः श्रुत्याय च वत्स्याय च नमः कार्याय च नेभ्याय च नमः सोऽध्याय च रस्याय च नमो नाद्याय च वैगन्धाय च नमः गोप्याय च वट्याय च नमो वस्याय च वस्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्र्याय च तप्याय च नमो आत्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः सङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे पदाय च दूरे पदाय च नमो अग्रे च हरीहरे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः चाराय नमः सम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवधराय च नमः चैत्याय च गोल्याय च नमः पार्याय च वार्याय च नमः प्रदन्नाय च तरणाय च नमः आधार्याय च सत्याय च भेन्याय च नमः गत्याय च प्रवाक्याय च नमः हिरण्याय च प्रवत्याय च नमः द्विगुण्डिलाय च क्षयनाय च नमः कपतिरे च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्थल्भ्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पादुं सव्याय च रथस्याय च नमः श्रुत्याय च हरिताय च नमो लोक्याय च लभ्याय च नमः ऊर्व्याय च सौर्याय च नमः वर्णसत्याय च नमो वक्रमाणाय च अभिघ्नते च नमो अखिलते च प्रखितते च नमो वखिरिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो चिन्वत्येभ्यो नमः निषदेभ्यो नमः नीलमकेभ्यः द्रापे अन्धसस्पदे दरिद्रनीललोहिता येनां पुरुषाणां मेनां पदूनां माभेर्मानोमये या ते रुद्र शिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी दयानामृतजीवदे युवागं रुद्राय तपसे कवर्धिने जयधीराय धरामहे मतिम् यथा नः समसद्धिपते चतस्पदे विश्वं पुट्टं ग्रामे अस्मिन्ननातुरन् मृडानो रुद्रोतमोमयस्कृते जयधीराय नमसा जयमते यच्छन्तयो समनुरायते प्रियादस्यामदवरुद्रप्रणीतो मानो मान्तबुधमानो अर्भगं मानवुक्षन्तबुधमानवुक्षित मानवधे पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीरुणः मानस्तोके तनये मान आयुषिमानो गोषुमानास्येदुरीरुणः वीरान्मानो रुद्रभामिदोपतिर्विश्वन्दो नमसा विधेमते आराध्य गोघ्नबुधभूर्यग्ने जयद्वीराय नमस्मे ते अस्तु। अधितदेव भ्रोत्यदासनः शर्म यच्छद्विबर्हाः सूर्यसदङ्गतसदैवानमृगन्न भीममुपहत्यमुग्र रुद्रतवानान्यन्ते अस्मन्निव बन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तपरिद्वेदस्य धर्मजनकायोः अवस्थिरामहवद्भ्यस्तनु समेढ्वस्तोकाय तनयाय मृडय मेढट्टमधिवतमधिवो नः सुमना भव। परमे वृक्षाय धन्याय वृद्धिमदानाचरविनागं बिभ्रदागहि विकिरितविलोकितनमजे याते सहस्रहुं एतयोन्यमस्मन्निभवन्तु ताः सहस्रादिदस्रबाहोस्तव हेतयः ताः बहवः पराचीनामुपाकृति सहस्राणि सहस्रो ये रुद्रादिभूम्याः तेषां सहस्रयोजने धन्वानि धन्वति अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाश्चितिकण्ठाः सर्वाधरक्षमातराः नीलग्रीवाश्चितिकण्ठादिवगुं रुद्रापसृताः ये वृक्षेषु सस्मितरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विसृतासक्तवद्धिनः ये अन्येषु विविद्धन्ति पात्रे विपदोदनान् ये पशापतिरक्षयैलभृताय ये तीर्थानि प्रचरन्ति श्रीकावन्तानि जङ्गिनः य एतावन्तश्च भूयांसस्तदिशो रुद्रावितस्थिरे एतावं सहस्रयोजने धन्वानि धन्वसि नमो रुद्रेभ्यो ये पृथिव्यागेऽन्तरिक्षे ये दिव्ये सामन्नं वादो वर्षमिषवस्तेभ्यो दश प्राचेतदक्षिणा दश प्रतीचेतदोदि चेतदोद्वास्तेभ्यो नमस्ते नाम्रयन्त ते यद्विश्वा यत्तनोऽभ्येतिदं बोधं वेददामि प्रियमपदं विजामहे सुगन्धिं भक्तिवर्धन उर्वारुकमिव बन्धनान् यो रुद्राग्नव्याप्सयवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु। तमट्टिः यस्ति सुष्ठुधन्वा यो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशो मनसाय रुद्रं नमो अभिर्देवमधुरन्तु वस्य अयं मे हस्तो भवानयं मे भवत्तरः अयं मे विश्ववेशजोऽयं शिवाभिमर्दनः एते सहस्रमयिदं वासा मृत्योमर्त्याय हन्तवे तान्यज्ञस्य मायया सर्वानभयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा। ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ शान्ति शान्ति शान्तिः। अस्ना विष्णु सजोषसे मा वर्धन्तु वाङ्गिरः युम्नैर्वाजे विरागते वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे सरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पाणश्च मे व्यानश्च मे सुश्च मे चित्तं च महातीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे चक्षुश्च मे फलं च मबोधश्च मे सहश्च म आजुश्च मे धरा च म आत्मा च मे धनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे हरोगुंसि च मे शरीराणि च मे ज्यैष्ठ्यं च आदिपद्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे देवा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्रागुजा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे दिशिश्च मे क्रीडा च मे मोदश्च मे जातं च मे गणिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यश्च मे सुखं च मे सुपदं च मे ऋद्धं च मे ऋद्धिश्च मे सुकृतं च मे क्लृप्तिश्च मे मतिश्च मे सुमतिश्च मे सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भसश्च मे द्रविणं च मे यन्ता च मे दर्दा च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे रसोश्च मे क्षीरं च मे लयश्च मे ऋतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातश्च मे दीर्घायुश्च च मे भयं च मे सुखं च मे शयनं च मे शोषा च मे सुदिनं च मे ऊर्ज मे सोऽनृता च मे पयश्च मे रसश्च मे कृतं च मे मधु च मे श्रद्धिश्च मे सपीतिश्च मे। वृष्टिश्च मे चैत्रञ्च मे औद्भित्यञ्च मे रयिश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे विबुध मे प्रबुध मे बहुध मे पूजश्च मे किरिश्च मे कूजवाश्च मे नञ्च मे बृहदश्च मे जवाहाश्च मे माजाहाश्च मे तिलाहाश्च मे मुद्राश्च मे गल्वाहाश्च मे गोधूमाश्च मे मधुराहाश्च मे प्रियङ्गवत्त मे नवत्त मे श्यामाकाश्च मे नीवाराश्च मे अस्माद मे मृत्तिकाद मे गिरयश्च मे पर्वताश्च मे शिखदाश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीशञ्च मे द्रपुश्च मे श्यावञ्च मे वीरुधश्च मवोषधयश्च मे कृष्णवत्यन्त मे कृष्णवत्यन्त मे ग्राम्या च मे वसव आरण्याश्च यज्ञेन कल्पन्तां कृतं च मे वित्तिश्च मे भूतन्त मे भूतिश्च मे वसुध मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च मजेमश्च मयितिश्च मे गतिश्च मे अग्निश्च मजिन्द्रश्च मे सोमश्च मजिन्द्रश्च मे सविता च मजिन्द्रश्च मे सरस्वती च मजिन्द्रश्च मे पूषा च मजिन्द्रश्च मे बृहस्पतिश्च मजिन्द्रश्च मे मित्रश्च मजिन्द्रश्च मे वरुणश्च मजिन्द्रश्च मे तुष्टा च मजिन्द्रश्च मे धाता च मजिन्द्रश्च मे स्विनौ च मजिन्द्रश्च मे मरुतश्च मजिन्द्रश्च मे विश्वे च मे देवादिन्द्रश्च मे पृथिवी च मजिन्द्रश्च मे अन्तरिक्षं च मजिन्द्रश्च मे द्यौश्च मजिन्द्रश्च मे दिशश्च मजिन्द्रश्च मे मूर्धा च मजिन्द्रश्च मे प्रजापतिश्च मजिन्द्रश्च मे अपुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे दिपतिश्च अपुंसुश्च मेऽन्तर्यामश्च मैन्द्रवायवश्च मे मैत्रावरुणश्च महाश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्दी च महाद्रेणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुद्ग्रहाश्च मे दिग्राह्याश्च मेन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे माहेन्द्रश्च मादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्रीवदश्च मे हार्योधनश्च मे विद्मश्च मे बर्हिश्च मे वेदिश्च मे दुष्णियाश्च मे श्रुतश्च मे समताश्च मे ग्रावाणश्च मे सर्वश्च मुपरवाश्च मे दिशवणे च मे द्रोणकलशश्च मे वाजव्याणि च मे आदवणीयश्च महाघ्नीन्द्रं च मे हविर्धानं च मे ग्रहाश्च मे पचताश्च मे स्वकाकारश्च मे अग्निश्च मे कर्मश्च मे रसश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे धितिश्च मे शक्वरीरङ्गुलयोदिशश्च मे यज्ञेन कल्पन्ताम् मृत्त मे सामद मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुदश्च मे होरात्रयोः बृहन्तरन्तरे च मे यज्ञेन कल्पेता गर्भाश्च मे वत्साश्च मे द्रवीश्च मे दिव्यवाच मे दिव्योही च मे पन्थाविश्च मे पन्थावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवा च मे तुर्योही च मे पट्टवा च मे पट्टौही च मे मुक्षा च मे पसा च मे रजभश्च मे नट्वाञ्च मे धेनुश्च मे आयुर्यज्ञेन कल्पताम् यज्ञेन कल्पताम् अमानो यज्ञेन कल्पताम् जानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पतागश्रोत्रैर्यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एकादश मे तिस्रश्च मे पञ्चदश मे सप्तदश मे नवदश मे एकादश मे त्रयोदश मे पञ्चदश मे सप्तदश मे नवदश मे एकविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिविंशतिश्च मे त्रयस्त्रिविंशतिश्च मे चतस्रश्च मे अष्टौ मे द्वादश च मे षोडश मे विंशतिश्च मे चतुर्विंशतिश्च मे द्वात्रिविंशतिश्च मे चत्वारिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे पादश्च प्रथमश्च क्रतुश्च शुभश्च मूर्धा च व्यग्नियश्चान्त्याजनश्चान्त्यश्च। भुवनस्य भुवनस्याधिपतिः इडादेव हुर्मणुर्यज्ञनेन्द्र पृथिवीमातर्मामाधिकुण्ठेर्मधुमणिष्ये मधुधनिष्ये मधुभक्षामि मधुबलिष्यामि मधुमदीन् देवेभ्यो वाचमुद्यासकं शुश्रूषेण्याः मनुष्येः दत्तं वा देवा अमन्त शोभायि पितरो न मदन्तो। ॐ शान्ति शान्ति शान्तिः। ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् एतराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः स्वाहा। ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् एतराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः स्वाहा। ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् एतराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः स्वाहा। ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यभगवतो देशवे नमः नमस्ते सुधन्वने बाहुभ्यामुदते नमः स्वाहा। या शिवतमा बभूवते नमः शिवा शरव्याया तपदया नोद्रमणय स्वाहा। या शिवा तनूरघोरा पापकाशिनी त्वया सर्वासन्तपया गिरिसन्तापितागिरि स्वाहा। यामिरङ्गिरिसन्तहस्ते विमर्शस्तवे शिवाङ्गिरित्रदाङ्गुरमायगुं शेपुरदण्डके स्वाहा। शिवेन वृता त्वा गिरिसाचामदामसि तदा न सर्वविद्यगतयक्ष्मकुङ्कुमनाथ स्वाहा। अद्यवोचति वक्ता प्रथमो देव्यो विषये अगेत सर्वान् ब्रह्मयं सर्वाश्रयादिधान्य स्वाहा। असव्यस्ताम्रारमसवप्रस्समङ्गलः ये चेमां रुद्रामितो चतुस्सदा सहस्रो वै सामुङ्गेन धीमहे स्वाहा। असव्यापसत्पतिनीलग्रीवो विलोहितः उदयनं गोपालचन्द्रचन्द्रहार्य स्वाहा। उदयनं विश्वभूतानि सरितामृडयाजिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे स्वाहा। अतो ये सत्त्वानन्देभ्यो करन्नमः प्रमुञ्चन्मनसुमयोराग्नियोजा स्वाहा। याश्चरेकसगिरवपराजापकवोपक अवदज्जनस्मकं सहस्राक्षरे सुरे शीलशल्यानामुखा शिवो न सुमना भव स्वाहा। वेद्यन्तरत्वपञ्चिलविषयोपानवाग्मुद अनेकनशेषवापुरुषसङ्गति स्वाहा। यादेः कर्मे दत्तमहस्ते भुवो नमः तया स्वाమి सुलक्ष्मया परिपूज स्वाहा। नमस्ते अस्ताय राजानाथाय हरे भाभ्यां नमो बाहुभ्यां तव जन्मने स्वाहा। परिते जन्मनो हेतिरसामृत्य विश्वदः अलोये स्वाहा। नमस्ते स्तवाय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमो नमः स्वाहा। नमो हिरण्यवागवे नान्दे दिशान्तपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय श्रीमदे महीनां पतये नमो नमो बभ्रसाय विव्याधिनेनां पतये नमो नमो हरिकेशाय पवित्रे पुट्टानां पतये नमो नमो भूते कीलकरां पतये नमो नमो रुद्राय दुराविने क्षेत्राणां पतये नमो नमो भूताय हन्त्याय मनानां पतये नमो नमो लोहिताय कपदे वृक्षाणां पतये नमो नमो मौने वाणिजाय वृक्षाणां पतये नमो नमो भुवन्दये वाणिवस्कृताय औषधीनां पतये नमो नमो जयगोदाय गन्धदेवतीनां पतये नमो नमः कृष्णवीराय दावदे सुतरां पतये नमः स्वाहा। सहमानाय राजिनः राजिनीनां पतये नमो नमः कगुवाय निसङ्गिने तेराणां पतये नमो नमो निसङ्गिने तिमधेस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायुनां पतये नमो नमो निसेवे परिचरायाण्यानां पतये नमो नमः श्रीकाभ्यां पतये नमो नमो शिवभ्यो नचन्द्रभ्यो प्रखण्डानां पतये नमो नमो श्रीजनेन्द्राय पुरुषाणां पतये नमो नमो शिवप्रखण्डाभ्यश्च नमो नमो आदिवानेभ्यः प्रतिदानेभ्यश्च नमो नमो आयुष्यभ्यश्च नमो नमो नमः नमो नमो आदीनेभ्यः शयानेभ्यश्च नमो नमो नमः नमो नमो नमः नमो नमः सभाभ्यः सभापतिभ्यश्च नमो नमो नमः शेभ्यः सपतिभ्यश्च नमो नमः स्वाहा। महाव्याधिनेभ्यः। देवेभ्यो विद्यन्देभ्यश्च वो नमो नमो गणेभ्यश्च वो नमो नमो वत्सेभ्यो वृक्षपतिभ्यश्च वो नमो नमो राजेभ्यो गणपतिभ्यश्च वो नमो नमो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महाग्रामभ्यश्च वो नमो नमो ऋषिभ्यो ऋतेभ्यश्च वो नमो नमो गणपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः चतुर्भ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमः चक्षुभ्यो नगारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः मुदितेभ्यो निधारेभ्यश्च वो नमो नमः ऋषिभ्यो नगरेभ्यश्च वो नमो नमः मृगेभ्यः समेभ्यश्च वो नमो नमः स्वभ्यः समरेभ्यश्च वो नमः स्वाहा। नमो भवाय रुद्राय नमः सर्वाय नमः नमो नीलग्रीवाय श्रीगण्डाय नमः समर्चने त्रिविक्रेताय नमः सहस्राक्षाय सर्वन्मने नमो वीराय विटाय नमो वीरोत्तमाय तेजमते नमो रसाय वामनाय नमो प्रभजे नमः नमो वृद्धाय समृद्धने नमो अग्र्याय तत्त्वाय नमः शीघ्राय शीघ्राय नमः पुण्याय कामसन्याय नमः स्रोतस्याय दीप्याय स्वाहा। निष्ठाय नमः पूर्वजाय चापरजाय नमः मध्यमाय चापकल्पाय नमो जगन्याय बुद्ध्याय नमः सौभ्याय बुद्ध्याय नमो याम्याय चेव्याय नमो वद्याय धान्याय नमो वन्याय दक्षाय नमः शिवाय तत्त्विसाय नमः अग्रेणाय जागृताय नमः शूलाय चापविदले नमो गर्भिणे च वरोधने नमो ब्रह्मिणे च वज्रे नमः सुधाय स्वाहा। नमो दन्तव्याय च नमो धनवे च प्रभुराय नमो दुर्गाय च प्रियाय नमो निरङ्गिणे च दुर्गये नमः दीक्षे च वेदाय नमः स्वाय च धर्मणे नमः सत्याय भद्राय नमः काट्याय च नित्याय नमः सुखाय सुखाय नमः नान्याय वेदाय नमः गोप्याय चापट्याय नमः वर्षाय च वर्षाय नमः मेघ्याय च विद्याय नमः इन्द्रियाय च अत्याय नमः वाद्याय देशाय नमः वासुभ्याय च वास्तवाय च स्वाहा। सोमाय च रुद्राय च नमः साम्राय च अरुणाय नमः संगाय च पृथ्व्याय च नमो उराय च भीमाय नमो अग्रेवधाय च उरेवधाय नमो अग्ने धनीरे नमो भ्यो हरिकेभ्यो नमस्काराय नमः शङ्कराय नमः योगाय नमः शङ्कराय नमः ईश्वराय नमः शिवाय च रुद्राय नमः दीर्याय च गुल्याय नमः कार्याय च वाद्याय नमः प्रकरणाय च धरणाय च भार्याय च दात्याय च सत्याय च भेद्याय च नमः सिगत्याय च प्रभात्याय च स्वाहा। नमैरण्याय च पर्वत्याय च नमः किंभ्याय च क्षयणाय च नमः कमले च मस्तये च नमः कोट्याय च विद्याय च नमः शङ्कराय केत्याय च नमः काट्याय च परेटाय नमः सत्याय नमो लोभ्याय च लोभ्याय नमो पुण्याय च सूर्याय नमः पुण्याय नमः सत्याय नमः भद्रमानाय च हृदये नमः अखिलये च प्रखिलये नमः अखिलेभ्यो देवानां हृदयेभ्यो नमः श्रीनकेभ्यो नमः श्रीनकेभ्यो नमः हरिदेभ्यो नमः हरिकेभ्यः स्वाहा। दिव्ये कामन्नपादो वर्तमानस्ते। प्राचे दश दक्षिणा प्रदेशे ततो देशे ततो द्वारतेभ्यो नमस्ते ददामि स्वाहा। यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नव च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुश्च मे चौच मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रथमश्च विदश्च चतुश्च भुवश्च मूर्धा च विज्ञेयश्चाद्यायनश्चाद्यश्च भुवनश्च भुवनश्चाधिपतिश्च स्वाहा। आदिवा सुरणो नो आयुधानिवरेणव ईशानस्य जगदा सुवादृशा आयिषा इन्द्रा दासो सा ओ हावा असे गौरवामदेव सत्योजात हृदय श्रीशिखा कवचनेत्र अस्त्रेभ्यः स्वाहा। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणाधिपतिः ब्रह्मा शिवो मे सदा शिवो महामहों शिवाय स्वाहा। विद्महे महादेवाय धीमहि ॐ शिवाय स्वाहा। घोरेभ्यो घोरघोरभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते स्वरूपेभ्यः ॐ शिवाय स्वाहा। देवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। ॐ शिवाय स्वाहा। जातं प्रपद्यामि सत्यो जाताय वै नमो नमः। भवे भवे नादिभवे भवत्समा भवोद्भवाय नमः। ॐ शिवाय स्वाहा। अनामिकादि विद्महे महातपाति धीमहि तन्नो गौरी प्रचोदयात् स्वाहा। ॐ शिवाय ॐ श्रीं वसुं वरदाय स्वाहा। ईश्वरस्वर सुर घोरघोरधर स्वाहा। परमङ्गच्छेदिनी भूतान्मन्दमन्द ज्वालादिग्वे ॐ सिं सिं त्रिकास्त्राय फट् स्वाहा। यमास्त्राय फट् स्वाहा। केशाय विद्महे वाग्विरुद्धाय धीमहि तन्नः शिवः प्रचोदयात् स्वाहा। हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा। जनाय विद्महे निराभासाय धीमहि सूक्ष्मः प्रचोदयात् स्वाहा। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नः प्रचोदयात् स्वाहा। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय श्रीमन्महादेवाय नमो नमः स्वाहा। हर हर नमः பார்வதி பதஜே ஹர ஹர மகாதேவா. என்னுடைய சிவ இறைவனே போற்றி. எந்நாட்டவர்க்கும் இறைவா போற்றி. ஓம் பூர்ணாஹுதி முக்தமான் ஜுஹோதி சர்வம் வை பூர்ணாஹுதிः சர்வமேவாப்னோதி. அथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति. ॐ हां हौं शिवाय वौषट्. नमः पार्वतीपतये. आचार्यः उपविश्य ॐ भो स्वाहा, ॐ भुवः स्वाहा, ॐ सुभः स्वाहा, भोद्भवः सुभः स्वाहा. आज्यपात्रं पूर्वतो निधाय ॐ अदितेन्वभग्यस्ताः, ॐ सरस्वतेन्वभग्यस्ताः. वन्निट्टमूर्ते नमः. धूपदीपौ दत्त्वा सघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः. उद्दीप्य स्वदादवेदो भग्नन्निर्ऋतिं मम पदोगिश्चमख्यमाहवदीवनन्ततिशोदिश. दीपं दर्शयामि भोद्भवस्तुमः प्रजापतेन त्वरेतानन्यो विस्ताजातानि परिता बभूव. यत्कामाच्चेदुघमस्तन्नो अस्तु वयकिश्चामपदयोरयीना. ॐ तन्महेशाय विद्महे वाक्विशुद्धाय धीमहि शिवप्रचोदयात्. ब्रह्मादिभ्यो बलिं दत्त्वा पूर्वे ॐ हां ब्रह्मणे स्वाहा, पश्चिमे ॐ ह्रीं विष्णवे स्वाहा, दक्षिणे ॐ हां रुद्राय स्वाहा, उत्तरे ॐ हां ईश्वराय स्वाहा, पूर्वमध्यमेकलायाम् इन्द्रादिभ्यः स्वाहा, पूर्वधोमेकलायां वज्रादिभ्यः स्वाहा. बलिस्थानेषु अर्घ्यं दत्त्वा होमसङ्ख्यां जप्त्वा तानि धर्माणि प्रथमान्यासन् देहनागं महिमानः सदन्ते यत्र पूर्वे साध्यासन्ति देवाः. आवाहनं न जानामि विसर्जनं पूजाविधिं न जानामि क्षम्यतां परमेश्वरा. सिद्धिर्भवतु मे देवा सुप्रसादात् महेश्वरा. समर्पयामि वेदिकायां भात्याजमनाद्यानि दत्त्वा अष्टपुष्पैः अभ्यर्च्य धूपदीपौ दत्त्वा रेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः. जातवेदो कामः सम्पुरुषं जगदे अभिप्रदग्नागयी श्रियामा परिपातय. दीपं दर्शयामि भोर्भुवस्सुवः मधुवातारतायते मधुक्षरन् दिषिन्दवः मधुनक्तमृदोदधि मधुमत्पार्थिभगुमृदः मधुमान्नो वनस्पतिर्मधुमाहुं वस्तु सूर्यः. मधो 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 निवेद्यानन्तरमाचमनीयं समर्पयामि. ॐ न तत्र सूर्यो भाति न चन्द्रधारकं नेमा विद्युतो भाण्डिकुतोऽयमग्निः मनुभाति सर्वं तस्य वादा सर्वविदं विभाति. सद्यो दातं प्रभज्यामि सद्यो दाताय वै नमो नमः. भवस्वमां भवोद्भवाय नमः.